कपोलौकालिका रक्षेत् कपोलौकालिका रक्षेत् कपोलौकालिका रक्षेत् कपोलौकालिका रक्षेत् कर्णमूले तु शाङ्करी कर्णमूले तु शाङ्करी कर्णमूले तु शाङ्करी कर्णमूले तु शाङ्करी नासिकायां सुगन्धा च नासिकायां सुगन्धा च नासिकायां सुगन्धा च नासिकायां सुगन्धा च तरोष्टे छचर्चिका उत्तरोष्ठे च चर्चिका उत्तरोष्ठे च चर्चिका उत्तरोष्ठे च चर्चिका अधरे छामृतकला अधरे चामृतकला अधरे चामृतकला अधरे चामृतकला जिह्वायाञ्च सरस्वती जिह्वायां च सरस्वती जिह्वायां च सरस्वती जिह्वायां च सरस्वती दन्तान् रक्षतु कौमारी दन्तान् रक्षतु कौमारी दन्तान् रक्षतु कौमारी दन्तान् रक्षतु कौमारी कण्ठमध्ये तु चण्डिका कंठमध्ये तु चंडिका कंठमध्ये तु चंडिका कंठमध्ये तु चंडिका घण्टिकां चित्रघण्टा च घंटिकां चित्रघंटा च घंटिकां चित्रघंटा च घंटिकां चित्रघंटा च महामाया च तालुके महामाया च तालुके महामाया च तालुके महामाया च तालुके कामाक्षी चिबुकं रक्षेत् कामाक्षी चिबुकं रक्षेत् कामाक्षी चिबुकं रक्षेत् कामाक्षी चिबुकं रक्षेत् वाचं मे सर्वमङ्गला वाचं मे सर्वमङ्गला वाचं मे सर्वमङ्गला वाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च ग्रीवायां भद्रकाली च ग्रीवायां भद्रकाली च ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी पृष्ठवंशे धनुर्धरी पृष्ठवंशे धनुर्धरी पृष्ठवंशे धनुर्धरी नीलग्रीवा बहिः कण्ठे नीलग्रीवा बहिः कण्ठे नीलग्रीवा बहिः कण्ठे नीलग्रीवा बहिः कण्ठे नलिकां नलकूभरी नलिकां नलकूबरी नलिकां नलकूबरी नलिकां नलकूबरी खड्गधारिण्युभौ स्कन्धौ खट्कधारिण्युभौ स्कन्धौ खट्कधारिण्युभौ स्कन्धौ खट्कधारिण्युभौ स्कन्धौ बाहू मे वज्रधारिणी बाहू मे वज्रधारिणी बाहू मे वज्रधारिणी बाहू मे वज्रधारिणी हस्तयोर्दण्डिनी रक्षेत् हस्तयोर्दण्डिनी रक्षेत् हस्तयोर्दण्डिनी रक्षेत् हस्तयोर्दण्डिनी रक्षेत् अंबिका चाङ्गुलीस्तथा अंबिका चाङ्गुलीस्तथा अंबिका चाङ्गुलीस्तथा अंबिका चाङ्गुलीस्तथा
नखाञ्छूलेश्वरी रक्षेत् नखाञ्छूलेश्वरी रक्षेत् नखाञ्छूलेश्वरी रक्षेत् नखाञ्छूलेश्वरी रक्षेत् कुक्षौ रक्षेन्नलेश्वरी कुक्षौ रक्षेन्नलेश्वरी कुक्षौ रक्षेन्नलेश्वरी कुक्षौ रक्षेन्नलेश्वरी तनौ रक्षेन्महालक्ष्मीर् स्तनौ रक्षेन्महालक्ष्मीर् स्तनौ रक्षेन्महालक्ष्मीर् स्तनौ रक्षेन्महालक्ष्मीर् मनःशोकविनाशिनी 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 हृदयं ललिता देवी हृदयं ललिता देवी हृदयं ललिता देवी हृदयं ललिता देवी उदरं शूलधारिणी उदरं शूलधारिणी उदरं शूलधारिणी उदरं शूलधारिणी नाभौ च कामिनी रक्षेत् नाभौ च कामिनी रक्षेत् नाभौ च कामिनी रक्षेत् नाभौ च कामिनी रक्षेत् गुह्यं गुह्येश्वरी तथा गुह्यं गुह्येश्वरी तथा गुह्यं गुह्येश्वरी तथा गुह्यं गुह्येश्वरी तथा कट्यां भगवती रक्षेत् कट्यां भगवती रक्षे कट्यां भगवती रक्षे कट्यां भगवती रक्षे जानुनी विन्ध्यवासिनी जानुनी विन्ध्यवासिनी जानुनी विन्ध्यवासिनी जानुनी विन्ध्यवासिनी भूतनाथा च मेढ्रं मे भूतनाथा च मेढ्रं मे भूतनाथा च मेढ्रं मे भूतनाथा च मेढ्रं मे ऊरू महिषवाहिनी ऊरु महिषवाहिनी ऊरु महिषवाहिनी ऊरु महिषवाहिनी जङ्गे महाबला प्रोक्ता जंघे महाबला प्रोक्ता जंघे महाबला प्रोक्ता जंघे महाबला प्रोक्ता बकामप्रदायिनी सर्वकामप्रदायिनी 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 गुल्पयोर्नारसिंही च गुल्पयोर्नारसिंही च गुल्फयोर्नारसिंही च गुल्फयोर्नारसिंही च आधौ चामिततेजसी पादौ चामिततेजसी पादौ चामिततेजसी पादौ चामिततेजसी पादाङ्गुली श्रीर्मे रक्षेत् पादाङ्गुली श्रीर्मे रक्षेत् पादाङ्गुली श्रीर्मे रक्षेत् पादाङ्गुली श्रीर्मे रक्षेत् पादाधस्तलवासिनी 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 नखान्दंष्ट्राकराळी च नखान्दंष्ट्राकराली च नखान्दंष्ट्राकराली च नखान्दंष्ट्राकराली च येषांश्चैर् केशांश्चैवोर्ध्वकेशिनी केशांश्चैवोर्ध्वकेशिनी
केशांश्चैवोर्ध्वकेशिनी रोमकूपेषु कौबेरी रोमकूपेषु कौबेरी रोमकूपेषु कौबेरी रोमकूपेषु कौबेरी त्वचं वागीश्वरी तथा त्वचं वागीश्वरी तथा त्वचं वागीश्वरी तथा त्वचं वागीश्वरी तथा रक्तमज्जावसामांसान् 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 अस्ति मेधांसि पार्वती यस्थिमेदांसि पार्वती यस्थिमेदांसि पार्वती यस्थिमेदांसि पार्वती अन्त्राणि कालरात्रिश्च अन्त्राणि कालरात्रिश्च अन्त्राणि कालरात्रिश्च अन्त्राणि कालरात्रिश्च पित्तं च मुकुटेश्वरी पित्तं च मुकुटेश्वरी पित्तं च मुकुटेश्वरी पित्तं च मुकुटेश्वरी पद्मावती पद्मकोशे पद्मावती पद्मकोशे पद्मावती पद्मकोशे पद्मावती पद्मकोशे कफे चूडामणिस्तथा कफे चूडामणिस्तथा कफे चूडामणिस्तथा कफे चूडामणिस्तथा ज्वालामुखी नखज्वाला ज्वालामुखी नखज्वाला ज्वालामुखी नखज्वाला ज्वालामुखी नखज्वाला अभेद्या सर्वसन्धिषु अभेद्या सर्वसन्धिषु अभेद्या सर्वसन्धिषु अभेद्या सर्वसन्धिषु शुक्रं ब्रह्माणि मे रक्षेत् शुक्रं ब्रह्माणि मे रक्षेत् शुक्रं ब्रह्माणि मे रक्षेत् शुक्रं ब्रह्माणि मे रक्षेत् छायां छत्रेश्वरी तथा छायां छत्रेश्वरी तथा छायां छत्रेश्वरी तथा छायां छत्रेश्वरी तथा अहङ्कारं मनोबुद्धिम् अहंकारं मनोबुद्धिम् अहंकारं मनोबुद्धिम् अहंकारं मनोबुद्धिम् रक्ष मे धर्मचारिणी रक्ष मे धर्मचारिणी रक्ष मे धर्मचारिणी रक्ष मे धर्मचारिणी प्राणापानौ तथा व्यानम् प्राणापानौ तथा व्यानम् प्राणापानौ तथा व्यानम् प्राणापानौ तथा व्यानम् समानो दानमेव च समानो दानमेव च समानो दानमेव च समानो दानमेव च यशः कीर्तिं च लक्ष्मींश्च यशः कीर्तिं च लक्ष्मींश्च यशः कीर्तिं च लक्ष्मींश्च यशः कीर्तिं च लक्ष्मींश्च तथा रक्षतु वैष्णवी सदा रक्षतु वैष्णवी सदा रक्षतु वैष्णवी सदा रक्षतु वैष्णवी गोत्रमिन्द्राणि मे रक्षेत् गोत्रमिन्द्राणि मे रक्षेत् गोत्रमिन्द्राणि मे रक्षेत् गोत्रमिन्द्राणि मे रक्षेत् पशून् मे रक्ष चण्डिके
पशून्मे रक्ष चण्डिके पशून्मे रक्ष चण्डिके पशून्मे रक्ष चण्डिके पुत्रान् रक्षेन्महालक्ष्मीर् पुत्रान् रक्षेन्महालक्ष्मीर् पुत्रान् रक्षेन्महालक्ष्मीर् पुत्रान् रक्षेन्महालक्ष्मीर् भार्यां रक्षतु भैरवी भार्यां रक्षतु भैरवी भार्यां रक्षतु भैरवी भार्यां रक्षतु भैरवी मार्गं क्षेमकरी रक्षेत् मार्गं क्षेमकरी रक्षेद् मार्गं क्षेमकरी रक्षेद् मार्गं क्षेमकरी रक्षेद् विजया सर्वतः स्थिता विजया सर्वतः स्थिता विजया सर्वतः स्थिता विजया सर्वतः स्थिता रक्षाहीनं तु यत्स्थानं रक्षाहीनं तु यत्स्थानं रक्षाहीनं तु यत्स्थानं रक्षाहीनं तु यत्स्थानं वर्जितं कवचेन तु वर्जितं कवचेन तु वर्जितं कवचेन तु वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवि तत्सर्वं रक्ष मे देवि तत्सर्वं रक्ष मे देवि तत्सर्वं रक्ष मे देवि जयन्ती पापनाशिनी जयन्ती पापनाशिनी जयन्ती पापनाशिनी जयन्ती पापनाशिनी पदमेकं न गच्छेत्तु पदमेकं न गच्छेत्तु पदमेकं न गच्छेत्तु पदमेकं न गच्छेत्तु यदीच्छेच्छुभमात्मनः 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 कवचेनावृतो नित्यम् कवचेनावृतो नित्यम् कवचेनावृतो नित्यम् कवचेनावृतो नित्यम् यत्र यत्राधिगच्छति यत्र यत्राधिगच्छति यत्र यत्राधिगच्छति यत्र यत्राधिगच्छति तत्र तत्रार्थलाभश्च तत्र तत्रार्थलाभश्च तत्र तत्रार्थलाभश्च तत्र तत्रार्थलाभश्च विजयः सार्वकामिकः विजयः सार्वकामिकः विजयः सार्वकामिकः विजयः सार्वकामिकः சார்வதானே இருக்கு புஸ்தகத்துல सार्वधान யம் யம் காமயதே காமம் यं यं कामयते कामं यं यं कामयते कामं यं यं कामयते कामं तं तं प्राप्नोति निश्चितम् तं तं प्राप्नोति निश्चितं तं तं प्राप्नोति निश्चितं तं तं प्राप्नोति निश्चितं परमैश्वर्यमतुलम् परमैश्वर्यमतुलं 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 प्राप्स्यते भूतले पुमान् प्राप्स्यते भूतले पुमान् प्राप्स्यते भूतले पुमान् प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यस् निर्भयो जायते मर्त्यस् निर्भयो जायते मर्त्यस्
मर्त्यस् निर्भयो जायते मर्त्यस् सङ्ग्रामेष्वपराजितः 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 सङ्ग्रामेष्वपराजितः. only half sh here, so it should be Sangrameshvaparajitah. That's why Sangrameshvaparajitah त्रैलोक्ये तु भवेत् पूज्यः त्रैलोक्ये तु भवेत् पूज्य त्रैलोक्ये तु भवेत् पूज्य त्रैलोक्ये तु भवेत् पूज्य कवचेनावृतः पुमान् कवचेनावृतः पुमान् कवचेनावृतः पुमान् कवचेनावृतः पुमान्. Anywhere where you see a visarga followed by a p, the akshara p, the sound will become the f sound, f as in father. That's why here it becomes kavachena vrittah puman. It should not be read as kavachena vrittah puman, or it should not be read as bhavet pujyaha. Whenever a visarga comes in the middle of a sentence, it is not pronounced. Bhavet kavatrailokye tu bhavet pujyak. The sound of the visarga needs to pujyak kavachena vrittah puman. It goes like that. Idam tu devyah kavacham. इदं तु देव्या कवचम् इदं तु देव्या कवचम् इदं तु देव्या कवचम्. देवानामपि दुर्लभम् देवानामपि दुर्लभम् देवानामपि दुर्लभम् देवानामपि दुर्लभम्. This is another example where devyaha visargam followed by a k. You will not see the f sound. You will just say idam tu devyah kavacham. That's all. But the following sentence, the next sentence, you will see a f sound because visarga followed by a p, akshara p. Yah patet prayato nityam. यः पठेत् प्रयतो नित्यम् यः पठेत् प्रयतो नित्यम् यः पठेत् प्रयतो नित्यम्. त्रिसन्ध्यं श्रद्धयान्वितः त्रिसन्ध्यं श्रद्धयान्वितः त्रिसन्ध्यं श्रद्धयान्वितः त्रिसन्ध्यं श्रद्धयान्वितः. दैवी कला भवेत् तस्य दैवी कला भवेत् तस्य दैवी कला भवेत् तस्य दैवी कला भवेत् तस्य. It is not Devi Kala. Here you must pay attention. It is Daivi Kala. Daivi Kala. Oh, yeah. Okay. Ye Parajitah. त्रैलोकेऽप्यपराजितः त्रैलोकेऽप्यपराजितः त्रैलोकेऽप्यपराजितः. In Sanskritam, the letter S, wherever you see, it is called an avarga symbol. It's like an English S. Wherever you see the letter S, the preceding akshara needs to be dragged a little bit. Trailokye pyapara trailokye api aparajitah becomes trailokye pyaparajitah. You must drag the preceding akshara a little bit so that the sound gets correctly pronounced. Trailokye pyaparajitah. जीवेत् वर्षशतं साग्रम् जीवेद् वर्षशतं साग्रम् जीवेद् वर्षशतं साग्रम् जीवेद् वर्षशतं साग्रम्. अपमृत्युविवर्जितः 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 अपमृत्युविवर्जितः. नश्यन्ति व्याधयः सर्वे नश्यन्ति व्याधयः सर्वे नश्यन्ति व्याधयः सर्वे नश्यन्ति व्याधयः सर्वे. Another example where visarga followed by the letter sa, Saraswati sa. Now the Saraswati sa sound will come over here.
vyadayas sarve. It should not be read as nashyanti vyadayah sarve. No, because again visarga comes in the middle of a sentence. First one. Second one, visarga followed by a sa takes the sound of the following akshara. So nashyanti vyadayas sarve luta visphotakadayah. लूता विस्फोटकादयः लूता विस्फोटकादयः लूता विस्फोटकादयः. In Sanskritam, although you see in Devanagari, the letter is pha, the pha. In Hindi, you will pronounce this akshara as pha. In Sanskritam, there is no sound for pha. It should be only pha, pha, but with a strong intonation. You have to stress a little bit on the pha. It's the second pha, pha, pha. So, lota vispotaka dayaha. That's why the pronunciation is like that. Stavaram jangamam vapi. स्थावरं जंगमं वापि स्थावरं जंगमं वापि स्थावरं जंगमं वापि Kritrimam chapi yadvisham. कृत्रिमं चापि यद्विषं कृत्रिमं चापि यद्विषं कृत्रिमं चापि यद्विषम्. Abhicharani sarvani. आभिचाराणि सर्वाणि आभिचाराणि सर्वाणि आभिचाराणि सर्वाणि. Generally, people go wrong here. They read it as abhicharani. It is not abhi, it is abhicharani sarvani. Mantra yantrani bhutale. मन्त्रयन्त्राणि भूतले मन्त्रयन्त्राणि भूतले मन्त्रयन्त्राणि भूतले. Bhuchara kecharastaiva. भूचराः खेचराश्चैव भूचराः खेचराश्चैव भूचराः खेचराश्चैव. Here again another example, visarga followed by a kha. So as a standard thumb rule, whatever is the following akshara, bring that akshara sound here. Bhucharah kecharaschaiva jalajashchopadeshikaah. जलजाश्चोपदेशिकाः जलजाश्चोपदेशिकाः जलजाश्चोपदेशिकाः. Sahajakulajamala. सहजाः कुलजामाला सहजाः कुलजामाला सहजाः कुलजामाला. Dakini dhakini tata. शाकिनी डाकिनी तथा शाकिनी डाकिनी तथा शाकिनी डाकिनी तथा. Antariksha ghora. अंतरिक्षचरा घोरा अंतरिक्षचरा घोरा अंतरिक्षचरा घोरा. Akinyascha mahabalaah. डाकिन्यश्च महाबलाः डाकिन्यश्च महाबलाः डाकिन्यश्च महाबलाः. ग्रहभूतपिशाचाश्च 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 ग्रहभूतपिशाचाश्च. यक्षगन्धर्वराक्षसाः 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 यक्षगन्धर्वराक्षसाः. ब्रह्मराक्षसवेताळा ब्रह्मराक्षसवेताला ब्रह्मराक्षसवेताला ब्रह्मराक्षसवेताला. कूष्माण्डा भैरवादयः कूष्माण्डा भैरवादयः कूष्माण्डा भैरवादयः कूष्माण्डा भैरवादयः. नश्यन्ति दर्शनात् तस्य
नश्यन्ति दर्शनात्तस्य नश्यन्ति दर्शनात्तस्य नश्यन्ति दर्शनात्तस्य Not tasya, so there is a double the under another the. So darshanat tasya. Kavache hridi samstite. कवचे हृदि संस्थिते कवचे हृदि संस्थिते कवचे हृदि संस्थिते मानोन्नतिर्भवेत्राज्ञस् मानोन्नतिर्भवेद्राज्ञस् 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 तेजो वृद्धिकरं परम् तेजो वृद्धिकरं परम् तेजो वृद्धिकरं परम् तेजो वृद्धिकरं परम् यशसा वर्धते सोऽपि यशसा वर्धते सोऽपि यशसा वर्धते सोऽपि यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले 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 जपेत् सप्तशतीं चण्डीं जपेत् सप्तशतीं चण्डीं जपेत् सप्तशतीं चण्डीं जपेत् सप्तशतीं चण्डीं कृत्वा तु कवचं पुरा कृत्वा तु कवचं पुरा कृत्वा तु कवचं पुरा कृत्वा तु कवचं पुरा यावद् भूमण्डलं धत्ते यावद् भूमण्डलं धत्ते यावद् भूमण्डलं धत्ते यावद् भूमण्डलं धत्ते शैलवनकाननम् सशैलवनकाननं सशैलवनकाननं सशैलवनकाननम् तावत् तिष्ठति मेदिन्याम् तावत् तिष्ठति मेदिन्यां तावत् तिष्ठति मेदिन्यां तावत् तिष्ठति मेदिन्यां सन्ततिः पुत्रपौत्रकी सन्ततिः पुत्रपौत्रिकी सन्ततिः पुत्रपौत्रिकी सन्ततिः पुत्रपौत्रिकी देहान्ते परमं स्थानम् देहान्ते परमं स्थानं देहान्ते परमं स्थानं देहान्ते परमं स्थानं यत्सुरैरपि दुर्लभम् यत्सुरैरपि दुर्लभम् यत्सुरैरपि दुर्लभम् यत्सुरैरपि दुर्लभम् प्राप्नोति पुरुषो नित्यम् प्राप्नोति पुरुषो नित्यम् प्राप्नोति पुरुषो नित्यम् प्राप्नोति पुरुषो नित्यम् महामाया प्रसादतः महामाया प्रसादतः महामाया प्रसादतः महामाया प्रसादतः ॐ श्रीजगदम्बार्पणमस्तु ॐ श्रीजगदम्बार्पणमस्तु ॐ श्रीजगदम्बार्पणमस्तु ॐ श्रीजगदम्बार्पणमस्तु